हरिः वो श्रीगुरुभ्यमः हरिः वो श्रीदत्तात्रिय अष्टचक्रबीजस्तोत्रम् दिगम्बरम् भस्मसुगन्धलेपनम् चक्रं त्रिशूलं डमरु गदा पद्मासनस्थं ऋषिदेववन्दितम् दत्तात्रेय ध्यानमभीष्टसिद्धिदम् पद्मे सचतुष्के वं शं शं सं वर्णविशालैः सुविशालैः रक्तं वन्नं श्रीभगवम् गणनाथं दत्तात्रियं श्रीगुरू प्रणतोऽस्मि स्वाधिष्ठानी ष्दलपद्मेतनुलिङ्गे मालाैः तद्वन्नविशालैः सुविशालैः पीतं वन्नं वाक्पतिरूपम् द्रुहिणं तं दत्तात्रियं श्रीगुरुमूर्तिं प्रणत्वास्मि नाभौ पद्मी पत्रदशाङ्के दवन्य लक्ष्मीकान्तं गरुडारूढं मणि श्रीगुरुमूर्तिं प्रणत्वापद्मा द्वादशपत्री कठवन्य अनाहतान्ते वृषभारूढं शिवरु सर्गस्थित्यन्तां कुर्वाणं धवलाङ्गम् दत्तात्रियं श्री णतोऽस्मिकण्ठस्थानि चक्रविशुद्धे कमलान्ति चन्द्राकारे षोडशपत्रे स्वरवन् मायाधीशं जीवशिवन्तं भगवन्तं दत्तात्रियं श्रीगुरुमूर्तिं प्रणतो ज्ञाचक्रे भ्रुकुटिस्थाने द्विदलान्ते हं क्षं बीजं ज्ञानसमुद्रं गुरुमूर्तिं विद्युद्वर्णं ज्ञानमयन्तम् नितलाक्षं दत्तात्रियं श्रीगुरुमूर्तिं प्रणतोस्मि मूर्ध्निस्थाने द्वारिजपद्मी शि बीजम् शुभ्रं वर्णं पत्र ललनाखे ॐ बीजाख्यम् वर्णसहस्रं तुर्यान्तम् दतात् श्रीगुरुमूर्तिं प्रणतोऽस्मि ब्रह्मानन्दं ब्रह्ममुकुन्दम् भगवन्तम् ब्रह्मज्ञानं ज्ञानं ज्ञानमयन्त्वं स्वयमे परमात्मानं ब्रह्म भसिताङ्गम् दत्तात्रि श्रीगुरुमूर्तिं प्रणतोऽस्मि शान्ताकारी शेषशयानं सुरवन् कोमलगात्रम् कमलाक्षं चिन्त्यरत्नं चिघनरूपं द्विजराजम् दत्तात्रियं श्री इति णत्वाीमच्छङ्कराचार्यविरचितम् अजपाजप श्री दत्तात्रेय अष्टचक्रबीजस् स्तोत्रं सम्पूर्णम् हरिःव